कृपासागराय शुकाव्यप्रदाय प्रणम्राखिलाभीष्टसन्तायकाय यतीन्द्रैरूपास्यां घ्रिपाथोरुहाय प्रबोधप्रदात्रे नमः शङ्कराय चिदानन्दरूपाय चिन्मुद्रिकोद्यत्करायेषपर्यायरूपाय तुभ्यम् मुदगीयमानाय वेदोत्तमाङ्गैः श्रितानन्ददात्रे नमः शङ्कराय जटाजूटमध्ये पुराया सुराणां धुनीसाध्यकर्मन्दिरोपस्य शम्भोः गले मल्लिका मालिका व्याजतस्ते विभातीति मन्ये गुरो किं तथैव न केन्दुप्रभाधूतनम्रालिहार्दां धकारव्रजायजमन्दस्मिताय महामोहपाथो निधेर्बाडवाय प्रशान्ताय कुर्मो नमः शङ्कराय प्रणम्रान्तरङ्गाब्जबोधप्रदात्रे दिवारात्रमव्याहतोस्त्राय कामम् क्षपेशाय चित्राय लक्ष्मक्षयाभ्यां विहीनाय कुर्मो नमः शङ्कराय प्रणम्रास्य पाथोजमोदप्रदात्रे सदान्तस्तमस्तोमसंहारकर्त्रे कुर्मो कर्मो पूर्वाय पूष्णे नमः शङ्कराय लतानां हृदब्जानि फुल्लानि शीघ्रं करोम्याशुयोगप्रदानेन नूनं प्रबोधाय चेत्थं सरोजानि धत्से प्रफुल्लानि किं भो गुरु ब्रूहि मह्यम् प्रभाधूतचन्द्रायुतायाखिलेष्ट प्रताया समूहाय शीघ्रम् प्रतिपायनं नम्रौघ दुःखाघपङ्क्तेः मुदा सर्वदा स्यान्नमः शङ्कराय विनिष्कासितानि शतत्वावबोधान्नतानां मनोभ्यो रजांसि प्रपन्नानि पादाम्बुजातं गुरो रक्तवस्त्रापदेशाद् बिभर्षि मतेर्वेदशीर्षाध्वसम्प्रापकाय नतानां जनानां कृपार्दैकटाक्षैः तते पापबृन्दस्य शीघ्रं निहन्त्रे स्मितास्याय कूर्मो नमः शङ्कराय सुपर्वोक्तिगन्धेन हीनाय तूर्णं पुरातोयाखिलग्नानदात्रे गर्वापहारस्य कर्त्रे पदाब्जमृदिना नमः शङ्कराय भवां भोधिमग्नान् जनान् दुःखयुक्तान् जवादुदिधिषुर्भवा नित्यहोऽहम् विदित्वा हि ते भोः सुखं निर्विशङ्क स्वपिम्यस्तयत्नः सुखं निर्विशङ्क स्वपिम्यस्तयत्नः